जय जय श्री सुदर्शना इदु न्यास दशकम स्टेप 1 श्रीमान् वेंकटनाथार्यः कवितार्किक केसरी वेदांताचार्य वर्यो मे सन्निधत्तां सदा हृदि अहं मद्रक्षण भरः मद्रक्षण फलं तथा न मम श्रीपतेरेवेति आत्मानं निक्षिपेत् बुधः न्यस्यामि अकिञ्चनः श्रीमन् अनुकूलः अन्यवर्जितः विश्वास प्रार्थनापूर्वम् आत्मरक्षा भरं त्वयि स्वामी स्वशेषं स्ववशं स्वभरत्वेन निर्भरं स्वदत्त स्वधिया स्वार्थं स्वस्मिन् न्यस्यति मां स्वयं श्रीमन्नभीष्ट वरद त्वामस्मि शरणं गतः एतद्देह अवसाने मां त्वत्पादं प्रापय स्वयं त्वच्छेषत्वे स्थिरधियं त्वत्प्राप्त्येक प्रयोजनं
प्रयोजनम् प्रयोजनम् निषिद्धकाम्य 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 रहितम् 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 कुरु माम् कुरु माम् कुरु माम् नित्य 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 किङ्करम् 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 देवी भूषण देवी भूषण देवी भूषण हेत्यादि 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 जुष्टस्य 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 भगवंस्तव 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 नित्यम् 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 निरपराधेषु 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 कैङ्कर्येषु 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 नियुङ्क्ष्व माम् नियुङ्क्ष्व माम् नियुङ्क्ष्व माम् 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 मदीयम् च मदीयम् च मदीयम् च निखिलम् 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 चेतना चेतन चेतना चेतन चेतना चेतन आत्मकम् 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 स्वकैङ्कर्य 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 उपकरणम् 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 वरद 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 स्वीकुरु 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 स्वयं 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 त्वदेक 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 रक्ष्यस्य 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 मम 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 त्वमेव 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 करुणाकर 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 न प्रवर्तय न प्रवर्तय न प्रवर्तय पापानि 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 प्रवृत्तानि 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 निवर्तय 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 अकृत्यानां च अकृत्यानां च अकृत्यानां च करणं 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 कृत्यानां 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 वर्जनं च मे वर्जनं च मे वर्जनं च मे क्षमस्व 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 निखिलं देव निखिलं देव निखिलं देव प्रणतार्तिहर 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 प्रभो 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 श्रीमान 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 नियत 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 पञ्चाङ्गम् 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 मद्रक्षण मद्रक्षण मद्रक्षण
भरार्पणम् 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 अचीकरत् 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 स्वयं स्वस्मिन् स्वयं स्वस्मिन् स्वयं स्वस्मिन् अतोऽहम् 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 इह निर्भरः इह निर्भरः इह निर्भरः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। वादित्विपशिरोभङ्गपञ्चाननपराक्रमः श्रीमान् वेङ्कटनाथार्यश्चिरम् विजयताम् भुवि। श्रीमते निगमान्तमहादेशिकाय नमः।